ओम मुनित्रयं नमस्कृत्य दुक्तिः परिभाव्य च वैयाकरणसिद्धान्तकौमुदीयं विरच्यते। सर्वेभ्यः श्रोतृभ्यः नमः। अस्माभिः गतपाठे यद्यत् पठितं तद् एकवारं स्मरामः। वयं वैयाकरणसिद्धान्तकौमुदी इत्याख्यस्य ग्रन्थस्य तत्र तद्धितेषु शैशिकप्रकरणे भवामः। शैशिकप्रकरणस्यास्य अस्माकं क्रमे तत्र 37 पाठः गतपाठः प्रवृत्तः। अस्मिन् 37 पाठे वयं सर्वादौ तावत् तत्र सूत्रं पठितवन्तः गोत्रचरणाद् बुञ् इति। तत्र तस्येदम् इत्यस्मिन् अर्थे षष्ठ्यन्तात् गोत्रवाचकात् चरणवाचकात् च शब्दात् वुञ् इति प्रत्ययो भवति इति हि तस्य अर्थः अस्माभिः दृष्टः। तत्र औपगवकम् इति रूपं च साधितं। तत्र वार्तिकमपि एकं पठितं चरणधर्माम्नाययोरिति वक्तव्यम् इति। एवं किल नाम तस्य वार्तिकस्य तत्र विशिष्टः अर्थः च नाम चरणवाचकात् प्रातिपदिकात् धर्मे अर्थे अपि च तत्र चरणात् धर्माम्नायः न तु चरणधर्माम्नायः चरणाद्धर्माम्नायः एवम् अपि च आम्नायार्थे नाम वेदाभ्यासार्थे च तत्र अयं प्रत्ययः भवति इति अर्थविशेषः अपि तत्र कश्चन योजितः। काठकम् इति रूपं तत्र साधितम्। एवं खलु कठेन प्रोक्तम् अधीयते तेषां धर्माः आम्नायः वा इति अर्थे तत्र काठकम् इति रूपम् अस्माभिः साधितम्। ततः सूत्रं पठितं एतद् एवं वार्तिकं तु पठितमेव चरणाद्धर्माम्नाययोरिति वक्तव्यं। ततः च सूत्रं सङ्घाङ्कलक्षणेष्वञ्ञामण इति सूत्रमपि पठितं। तत्र सङ्घार्थे अङ्कार्थे नाम चिह्नविशेषार्थे लक्षणार्थे च गोत्रप्रत्ययान्तात् अञन्तात् यञन्तात् इञन्तात् च तत्र तस्येदमित्यस्मिन् अर्थे अण् इति प्रत्ययो भवति इति तस्य अर्थः दृष्टः। तत्र अर्थेषु घोषग्रहणम् अपि कर्तव्यम् इति वार्तिकमपि पठितं घोषग्रहणमपि कर्तव्यम् इति। अतः एतत् सूत्रं वार्तिकं च आदाय तत्र अस्माभिः रूपं बैदः इति साधितं। सङ्घः अङ्कः घोषः वा बैदः इति रूपं साधितं। बैदं लक्षणं ञयन्तात् गार्गः गार्गम् इयन्तात् दाक्षः दाक्षम् इति तत्र दृष्टं। परम्परासम्बन्धः अङ्कः नाम अङ्कशब्दस्य अयं कश्चन अर्थः भवति इत्यस्यापि स्पष्टीकरणं कृतं। तत्र साक्षात् नाम साक्षात् तस्मिन्नेव विद्यते इति तत्तु तत्र लक्षणम् इत्युच्यते इति दृष्टम्। ततः सूत्रं पठितं शाकलाद्वा इति। शाकलाद्वा इति सूत्रस्य अस्माभिः अर्थः दृष्टः यत् सङ्घाङ्कलक्षणघोषादिषु अर्थेषु गम्यमानेषु तत्र गोत्रप्रत्ययान्तात् तत्र गोत्रप्रत्ययान्तः यः शाकल्यति शब्दः वर्तते ञयन्तः तस्मात् तस्येदमित्यस्मिन् अर्थे विकल्पेन अण् इति प्रत्ययः भवति इति। पक्षे चरणत्वाद् मुञ् इत्युक्तम्। अतः शकलेन प्रोक्तम् अधीयते ते शाकलाः भवन्ति इति तत्र उदाहरणम् अस्माभिः दृष्टं। तेषां सङ्घः अङ्कः घोषः वा शाकलकः लक्षणे क्लीबता नाम लक्षणे तु क्लीबता शाकलकम् इति रूपं भविष्यति अथवा शाकलम् इति। यतः एते अपि अर्थाः अत्र ग्राह्याः खलु अतः। तदनन्तरम् अस्माभिः सूत्रमारब्धं छन्दोगौक्थिकयाज्ञिकबहुवचनटान्यः इति। सूत्रस्य अर्थः दृष्टः यत्
षष्ठ्यन्तात् प्रातिपदिकात् तत्र औक्थिक याज्ञिक बहुरुच् अपि च नट इत्येतेभ्यः शब्देभ्यः तस्येदम् इत्यस्मिन् अर्थे ञ इति प्रत्ययो भवति, तस्य य इति अवशिष्यते। सम्यक्। ततः तत्र क्रमशः अस्माभिः रूपाणि दृष्टानि। यथा प्रथमतया तत्र रूपं दृष्टं छान्दोग्यं, छन्दोगानां धर्मः, आम्नायो वा छान्दोग्यम्, एवं खलु। एवमेव औक्थिकानां धर्मः आम्नायः वा औक्थिक्यम्, एवमेव तत्र याज्ञिकानां धर्मः आम्नायो वा याज्ञिक्यम्, एवमेव तत्र बहृचानां धर्मः आम्नायः वा बाहृच्यम्, अथवा धर्मः चेत् बाहृच्यः इति इमानि रूपाणि तत्र अस्माभिः दृष्टानि। सम्यक्। तत्र व्याख्याता अस्य सूत्रार्थः उक्तः, नाम गतपाठस्य अन्ते व्याख्यायाः पङ्क्तयः इत्थम् आसन्। छन्दोगादीनां चरणत्वात् धर्माम्नाययोः इति सम्बध्यते। छन्दोग औक्थिक याज्ञिक बहुर्च नट एभ्यः धर्मे आम्नाये च इदन्त्वेन विवक्षिते ञः स्यादित्यर्थः। नाम ञ इति प्रत्ययो भवेत्, प्रत्ययः भवति इति अस्य अर्थः। समीचीनं। ततः एतावान् विषयः अस्माभिः पठितः। अपि च आं गतपाठे कश्चन पक्षोऽपि उत्थापितः व्याख्यात्रा। सः कः इति चेत्, ननु नटस्य अचरणत्वात् तत्र धर्माम्नाययोः कथमन्वयः इत्याशङ्कते इति। तस्य चरणत्वं नास्ति खलु, चरणात् धर्माम्नाययोः इत्युक्तं खलु इत्याशङ्कते। नाम तत्र तस्मादपि धर्माम्नाययोः कथं वा अयं प्रत्ययः भवितुमर्हति, ञ इति प्रत्ययः, नाट्यम् इति रूपं खलु साधितं, तत् कथं नोपपद्येत किल इति शङ्क्यते इति शङ्कते। किं शङ्कते तत्तु अग्रे इदानीम् अस्मिन् पाठे अस्माभिः पठनीयं वर्तते। एतावान् विषयः अस्माभिः गते पाठे पठितः इत्येवञ्च अयं विषयः अस्माकं अयं पाठः 37 पाठः प्रवृत्तः। अधुना शैक्षिकप्रकरणस्यास्य तत्र 38 पाठः एषः आरब्धो भवति। तत्र आम्, किं शङ्कते इति चेत् तद् मूलं प्रति इङ्गितं करोति व्याख्याता। किं कथयति पश्यन्तु। चरणात् धर्माम्नाययोरित्युक्तमिति, नाम चरणात् धर्माम्नाययोः इत्युक्तं व्याख्यात्रा तत्र उच्यते। यद्यपीति शेषः, इत्युक्तं यद्यपि, एवं खलु, परिहरति तत्साहचर्यात् इति। तथापि तर्हि तत्र मूले तथापि इत्यपि योजनीयं। वाक्यं भवन्तः सरलतया एवम् अवगन्तुं शक्ष्यन्ति इति व्याख्याता अस्माकं कृते सारल्यम् उपपाद्य कथयन् अस्ति। तथापि इति, एवं खलु। तर्हि तत्र तदेव, तथापि छन्दोगादिसाहचर्यात् नटशब्दादपि धर्माम्नाययोरेव प्रत्ययः इत्यर्थः। कथय मूले पश्यन्तु। तथापि तत्साहचर्य, मूले तु तत्साहचर्य इत्येव उक्तं। तत्साहचर्यात् नटशब्दादपि तयोरेव, नाम तत्साहचर्यात् इति। नाम तत्साहचर्यात् किं साहचर्यात् तद्व्याख्यात्र स्पष्टीक्रियमाणं वर्तते। छन्दोगादिसाहचर्यात्, सूत्रे छन्दोग औक्थिक याज्ञिक बहुर्चटाञ्ञः, तत्साहचर्यात् नटशब्दादपि, नाम नटशब्दादपि प्रकृते धर्माम्नाययोरेव, नाम धर्मार्थे आम्नायार्थे च गम्यमाने एव अत्रापि प्रत्ययो भवति इत्यर्थः। यत् छन्दोगौक्तिक इत्यादि सर्व एतत् चरणसम्बन्धः वर्तते खलु एतेषां चरणशब्देन। चरण शाखाध्येतृवाचकः इति खलु पूर्वमुक्तम्।
अतः अस्मादपि तयोरेव नाम तयोरेव अर्थयोः इत्यर्थः। नाम धर्मां न्याययोः अर्थयोः इति। समीचीनम् इति तर्हि अत्रापि तस्मिन् तयोरेव अर्थयोः ञ इति प्रत्ययः बोध्यः इत्यर्थः। समीचीनम्। अयं विशेषः अस्मिन् सूत्रे भवति। सम्यक्। इदानीं वयं तत्र अग्रिमं सूत्रं प्रविशामः। अग्रिमं च सूत्रं भवति एवं। कथं न दण्डमाणवान्ते वासिषु इति। तत्र न इति प्रथमं पदम् अव्ययभूतम् एवं किल। ततश्च द्वितीयं पदं भवति दण्डमाणवान्ते वासिषु इति सप्तम्यन्तं पदं भवति। तत्र कथं विग्रहः इति चेत् दण्डमाणवाश्च अन्तेवासिनश्च दण्डमाणवान्ते वासिनः तेषु दण्डमाणवान्ते वासिषु इत्येवं तत्र सप्तमी विभक्तिः बहुवचनं च बोध्यम्। तदेव व्याख्यात्र अपि उच्यते, विग्रह उच्यमानः वर्तते दण्डमाणवाश्च अन्तेवासिनश्च तेषु इति द्वन्द्वः। एवं किल। तर्हि सूत्रार्थः कर्तव्यश्चेत् किं किम् अनुवर्तते तदपि खलु ज्ञातव्यं। गोत्रचरणाद्वै इत्यस्मात् सूत्रात् अखिलमपि पदम् अनुवर्तते, नाम सर्वं तत् सूत्रम् अनुवर्तते। तस्येदम् इति अनुवर्तते। प्रत्ययः परश्च ज्ञाप्रातिपदिकात् तद्धिताः समर्थानां प्रथमा द्वा शेषे एतत् सर्वमपि तत्र लभ्यते। ततः सूत्रार्थः तत्र व्याख्याने तावत् साक्षात् उदाहरणचर्चा एव नैव सूत्रार्थः उक्तः अस्ति। पश्यन्तु। दण्डप्रधानाः माणवाः दण्डमाणवाः नाम दण्डमाणवाः इत्यत्र इतोपि स्पष्टतया विग्रहं कथयति। उत्तरपदलोपः अत्र अस्ति। उत्तरपदलोपी समासेषु अस्माभिः सः विधिः कश्चन पठितः, सः अत्र वर्तते। आम्, तर्हि किमित्युच्यते चेत् दण्डप्रधानाः माणवाः नाम बटवः एवं खलु, अथवा माणवकाः। तत्र स्वार्थे कप्रत्ययादिकं कृत्वा माणवकाः इत्यपि उच्यते, परन्तु तत्तु प्रकृते माणवक इति शब्दः न प्रयुक्तः, प्रकृतमाणव इति शब्दः प्रयुक्तः। अतः दण्डप्रधानाः माणवाः दण्डमाणवाः प्रधान इति शब्दस्य लोपो भवति तत्र। तेषु शिष्येषु च एवं तेषु शिष्येषु च मुञ् न स्यात् इति। एवं खलु। नाम तत्र गोत्रवाचकाः शब्दाः यः वर्तते तस्मात् गोत्रवाचकात् शब्दात् तत्रापि कीदृशात् षष्ठ्यन्तात्। तत्र दण्डमाणवार्थे गम्यमाने शिष्यार्थे अन्तेवासी शिष्यः भवति, शिष्यार्थे च गम्यमाने तस्येदमित्यस्मिन् अर्थे उञ् इति प्रत्ययो भवति। प्रत्ययः न भवति, निषेधः एतेन उच्यते, निषेधः उच्यते। उदाह्रियते किं दाक्षाः दण्डमाणवाः शिष्याः वा इति। तर्हि तत्र क्रमं दर्शयति व्याख्याता। दक्षस्य अपत्यं दाक्षिः एवं खलु। तस्य इमे दण्डमाणवाः शिष्याः वा, तस्य इमे दण्डमाणवाः शिष्याः वा नाम तस्य एते दण्डमाणवाः वर्तन्ते, दण्डप्रधानाः माणवाः, तस्य बटवः इति, तस्य आश्रमे ये बटवः सन्ति ते एते शिष्याः वा इत्यर्थे। नाम अस्मिन् अर्थे गोत्रत्वलक्षणो मुञ् न भवति,
किन्तु औत्सर्गिकः अणेव तत्र भवति। अतः रूपं किं दाक्षाः इति साध्यते खलु। अतः दाक्षी इत्यस्मात् प्रकृते वै न भवति, अस्मादीयन्तात् अणेव भवति, दाक्षी अण। पर्जन्यवल्लक्षणप्रवृत्त्या वृद्धिः इकारलोपः दाक्ष अदाक्षा बहुवचने जसि सति दाक्षाः इति रूपं भवति। सम्यक् इति प्रकृते अयं विशेषः एतत् सूत्रगतो भवति। समीचीनं। ततः परं प्रकृते तत्र सूत्रमारभ्यते। अग्रिमं च सूत्रं वर्तते एवं रैवतिकादिभ्यश्चः इति। तत्र रैवतिकादिभ्यः इति एकं पदं भवति, पञ्चमी विभक्तेः बहुवचनान्तमिदं पदं भवति। छः इति तत्र प्रथमान्तं पदं भवति। समीचीनं। तत्र विग्रहः ज्ञेयः। रैवतिकः आदिः येषां ते रैवतिकादयः तेभ्यः रैवतिकादिभ्यः पञ्चमी विभक्तेः बहुवचनान्तमिदं रूपं भवति। छः इति प्रथमान्तं रूपं भवति। समीचीनं। तत्र गोत्रचरणाद्वञ् इति अनुवर्तते, तस्येदम् इत्यनुवर्तते। प्रत्ययः परश्च ज्ञाप्रातिपदिकात् तद्धिताः समर्थानां प्रथमाद्वा शेषे इति सर्वमपि अनुवर्तते। किं कथयति व्याख्याता तस्येदमित्यर्थे इति। कथयति शेषपूरणं मूले पश्यन्तु। तस्येदमित्यर्थे नाम तस्येदमित्यस्मिन्नर्थे रैवतिकादिगणे पठितेभ्यः शब्देभ्यः षष्ठ्यन्तेभ्यः च प्रत्ययो भवति इत्यर्थः सूत्रस्य भवति। एवं खलु। अग्रे कथयति व्याख्याता उञ् इति मूले पश्यन्तु। उञोपवादः उञ् इति प्रत्ययस्य अयम् अपवादो भवति इति। एवं खलु। कथयति गोत्रत्वलक्षण उञोपवादित्यर्थः। गोत्रान्ताद् यः उञ् भवति तस्यायमपवादः भवति इति। एवं खलु। तर्हि प्रकृते गोत्रवाचकाः एव अपेक्षिताः। रेवतिगणे पठिताः शब्दाः गोत्रवाचकात् तेभ्यः तस्येदमित्यस्मिन् अर्थे तत्र छप् प्रत्ययः भवति। उञं प्रबाध्य इति रूपं पश्यन्तु। रैवतिकीयम्। एवं खलु। तत्र उच्यते रेवत्याः अपत्यं रैवतिकः। एवं खलु। कथयति रेवत्यादिभ्यष्ठक् पूर्वं सूत्रं पठितं खलु अस्माभिः। तेन ठक् भवति, सः तु अपत्यार्थकः, अतः रैवतिकः इति रूपं सिद्धं भवति। अग्रे कथयति रैवतिकस्य इदम् इत्यस्मिन् अर्थे तु तत्र प्रकृतसूत्रेण छ प्रत्ययो भवति। रैवतिक छ इ आदेशः। सम्यक्। रैवतिका इय ककारोत्तरवर्तिनः अकारस्य लोपः। रैवतिक् इय रैवतिकीय। ततः सुप्रत्ययः सस्य रुत्वे विसर्गे सति रैवतिकीयः इति रूपं तत्र भवति सिद्धम्। सम्यक्। ततः एतावति सिद्धे ततः उच्यते अग्रिमम् उदाहरणं बैजवापीयं। सम्यक्। आम्, गणपाठः पठनीयः। ततः सत्यं सः मया विस्मृतः, अधुना पठ्यते। रैवतिक स्वापिषि क्षयीमवृद्धि गौरग्रीवि औदमेधि औदवापि बैजवापि। एवम् अन्तिमं शब्दं च गणस्य आदाय एकमितोपि उदाहरणं ददाति। बैजवापीयम्। अग्रे व्याख्याता तत् साधयन्नस्ति। कथयति बीजवापस्य अपत्यं बैजवापिः। एवं खलु। अदन्तत्वात् इय अपत्यार्थे। एवं खलु।
तस्येदम् इति विग्रहः न बैजवापेः इदं कः किं बैजवापीयं च प्रत्यये सति इ आदेशे बैजवापी इत्यस्य इकारस्य लोपे सति बैजवाप ईय बैजवापीया बैजवापीयम् इति रूपं तत्र भवति सिद्धम्। समीचीनम् इति एतावान् विशेषः एतस्मिन् सूत्रे वर्तते। अधुना वयम् अग्रिमं सूत्रं पठामः। अग्रिमं च भवति अत्र सूत्रम् एवं कौपिञ्जलहास्तिपदादण् इति सूत्रे कौपिञ्जलहास्तिपदात् इति प्रथमं पदं भवति। पञ्चम्यन्तं पञ्चमी विभक्तेः एकवचनान्तं भवति। ततः अण इति प्रथमान्तं भवति। तत्र कौपिञ्जलश्च हास्तिपदश्च कौपिञ्जलहास्तिपदं तस्मात् कौपिञ्जलहास्तिपदात् इति पञ्चम्यन्तमित्युक्तमेव अणिति प्रथमान्तं प्रकृते तस्येदं प्रत्ययः परश्च ज्ञाप्रातिपदिकात् तद्धिताः समर्थानां प्रथमाद्वा शेषे इत्येतत् सर्वमपि अनुवर्तते। समीचीनम्। ततः अर्थः कर्तव्यः, सूत्रस्य अर्थः ज्ञेयः। मूले तावत् तत्र उदाहरणमेव उक्तम्। सूत्रस्य कः अर्थः इति चेत् कौपिञ्जल इति शब्दात् हास्तिपद इति शब्दात् च षष्ठ्यन्तात् तस्येदमित्यस्मिन् अर्थे अण् इति प्रत्ययो भवति इत्यर्थः। मूले कथयति कुपिञ्जलस्यापत्यं कथयति कुपिञ्जलस्य अपत्यम् इत्यनन्तरम् इत्यर्थे इति शेषः। कुपिञ्जलस्य अपत्यम् इत्यस्मिन् अर्थे प्रकृते अणप्रत्ययो भवति इति। रूपसिद्धिः तु अग्रे करिष्यते। किं साधयिष्यते तत्र कौपिञ्जलः अपि च हास्तिपदः इति तत्पश्चात् साधिष्यते। ततः पूर्वं सूत्रगतं कञ्चन विशेषमस्ति कथयन्। किं कथयति पश्यन्तु। इहेति मूले पश्यन्तु इहैव निपातनादण् इति। नाम अत्रैव निपातनात् अणप्रत्ययः भवति। क्व कौपिञ्जलिशब्दे हास्तिपदिति शब्दे च प्रायः शब्दद्वये अपि पश्यामः अग्रे। कथयति अस्मिन् वार्तिके कौपिञ्जलेति निर्देशात् कौपिञ्जल इति एवं पठितं खलु। अतः इयं बाधित्वा अणित्यर्थः अदन्तः खलु शब्दः कुपिञ्जल इति शब्दः। तस्मात् इया खलु भाव्यम् अपत्यार्थकेन। परन्तु अत्रैव सूत्रे निपातनात् तत्र अणबोध्यः इति अग्रे कथयति। मूले पश्यन्तु व्याख्याता तत्र इङ्गितं करोति तदन्तादिति। किमुक्तं मूले तदन्तात् पुनरण् अनन्तात् तस्येदमित्यर्थे अनेन वार्तिकेन पुनरಣಿत्यर्थः नाम पुनः अण भवति। एवं खलु। तर्हि तत्र शङ्का जायते कुतः पुनः अण कर्तव्यः। एकेनैव अण कौपिञ्जलः इति रूपं सिद्धं भवति खलु। परन्तु अर्थभेदः अस्ति खलु। अयम् अण पुनः यः अण अत्र विहितः सः तत्र तस्येदमित्यस्मिन् अर्थे वर्तते। अपि च कथयति प्रयोजनमपि अस्ति। मूले पश्यन्तु गोत्रउञोपवादः नाम गोत्रजनाद् उञ् इत्यनेन अत्र उञ् प्राप्तः तं उञं प्रबाध्य अयम् अण भवति। अन्यथा कौपिञ्जलकः इति अनिष्टं रूपं भवति स्म। कौपिञ्जलः इत्येव रूपम् अपेक्षितम्। एवं किल। तत्र कुपिञ्जलस्य अपत्यम् इत्यस्मिन् अर्थे
अण भवति, कौपिञ्जले शब्दः सिद्धः भवति, तर्हि कौपिञ्जलस्य इदम् इत्यस्मिन् अर्थे पुनः अण भवति, उयं प्रबाध्य, अतः कौपिञ्जलः इति रूपं सिद्धं भवति, कौपिञ्जलस्य अयम् इति वा इदं वा इत्यस्मिन् अर्थे वा। गोत्रौण्योः अपवादः इत्युक्तमेव। आम्, अत्र एकः विषयः इतोपि विशेषेण वक्तव्यः। क्वचिदिदं सूत्रं न वार्तिकत्वेन दृश्यते, इदं वचनं किं कौपिञ्जलः अस्ति पदादण, परन्तु क्वचित् सूत्रत्वेनापि दृश्यते। सम्यक्। बालमनोरमाकारानुसारेण इदं सूत्रत्वेन इदं वार्तिकत्वेन दृश्यते, अतः एव इहेति इत्यत्र कथयति किम् अस्मिन् वार्तिके कौपिञ्जलस्य कौपिञ्जलेति निर्देशात् इति अत एव कथयन् अस्ति, एवं खलु। ततः अपरमुदाहरणं हस्तिपादस्येति, मूले उक्तं खलु, हस्तिपादस्यापत्यं हस्तिपादः, तत्र प्रक्रियां दर्शयति। हस्तिनैव पादौ अस्यति विग्रहः, पादस्य लोपो हस्त्यादिभ्यः इति सूत्रं पठितं खलु पूर्वम्, इति न भवति। नाम दकारोत्तरवर्धनः अकारस्य लोपः भवेत् खलु, कुतः कथयति हस्त्यादिभ्यः इति प्रतिषेधः, नाम हस्त्यादिगणे पठिताः ये सन्ति शब्दाः तेभ्यः परतः विद्यमानस्य तत्र पादशब्दस्य लोपो न भवति इति। पादस्य पदादेशः च अत्र भवत्येव खलु। एवं खलु। तर्हि प्रकृते तदेव पादस्य लोपः अहस्त्यादिभ्यः इति खलु उच्यते। तस्य नाम पाद इत्यत्र विद्यमानः यः अन्त्यः अकारः तस्य लोपः न भवति तावदेव। अपि च तस्य स्थाने पदादेशेनापि भाव्यं खलु, अन्यथा पकारोत्तरवर्ती यः अकारः वर्तते सः कथं वा लुप्येत, सः ह्रस्व अकारत्वं कथं प्राप्नुयात्। यदा विग्रहः तु दर्शितः हस्तिपादस्य, तत्र कः विग्रहः प्रदर्शितः, हस्तिनः पादौ अस्येति विग्रहः, हस्तिनः इव पादौ अस्येति इति विग्रहः, एवं रीत्या खलु विग्रहः तत्र प्रदर्शितः। ततश्च उक्तं नाम तदेव पादस्य लोपो हस्त्यादिभ्यः इति न भवति इति। अहस्त्यादिभ्यः इति प्रतिषेधः, तत्तु सत्यं, परन्तु पादः पत् इति भवति वा इति, पदादेशः अपि भवति वा इति, अन्यथा पकारोत्तरवर्ती अकारः कथं श्रूयेत, अतः पादस्य लोपो हस्त्यादिभ्यः इत्यत्रत्या प्रक्रिया सकृत् पुनः द्रष्टव्या। सम्यक्। परन्तु तत्र पादस्य अन्त्यस्य अकारस्य लोपः न भवति अहस्त्यादिभ्यः इति पाठसामर्थ्यात्। तत्र तु व्याघ्रपात् इत्यादीनि एव उदाहरणानि साध्यन्ते, तत्र तु पदादेशः इति नोच्यते, एवं खलु। तर्हि हस्तिपाद इति यदा जातं तर्हि प्रकृते अस्तु अन्त्यस्य लोपः न भवति इति अङ्गीकुर्मः, तर्हि हस्तिपद इति पद इति कुतः आगतं, यतः पाद इति शब्दस्य एव खलु अकारस्य अन्ते लोपः उच्यते, तदेव। अतः एव प्रकृते यः पदादेशः यः वर्तते सः अपि निपातनादेव ज्ञेयः इत्येव। व्याख्यात्रा तद्विषये नोक्तं वा इति भाति, अथवा अग्रे वक्ष्यते वा। आमामां सत्यं, कथयन्नस्ति, सम्यक्, अस्माकं शङ्का उत्तमा एव। अस्तु, गच्छामः, एवमेव क्रमेण गच्छामः। कथयति हस्तिपादस्य अपत्यं हास्तिपदः, तदेव हास्तिपदः इति रूपं सिद्धं भवति। कथयति अतयं बाधित्वा अतएव निपातनाद् अणपद्भावश्च, अत्र अस्ति अस्माकं शङ्कायाः समाधानं। नाम अस्मिन् सूत्रे निपातनबलादेव प्रकृते पद्भावः, नाम तत्र
सत्यं निपातनात् अण् पदभावश्च, नाम तत्र अकारान्तः खलु अयं शब्दः पाद इति, अतः इयाभाव्यं खलु अपत्यार्थकेन, परन्तु निपातनात् अणेव भवति, पदभावश्च, नाम पादशब्दस्य पदभावोऽपि भवति इत्यर्थः। समीचीनं, निपातनवशादेव। तर्हि प्रकृते अग्रे उच्यते हास्तिपदस्य अयम् इत्यर्थे अनेन अणिति भावः, नाम अस्मिन् अर्थे अनेन अण् भवति। अतः हास्तिपदस्य अयम् इत्यस्मिन् अर्थे अणि सति हास्तिपदः इति रूपं सिद्धं भवति। अग्रे कथयति गोत्रवुञोपवादः, नाम गोत्रचरणाद् वुञ् इत्यनेन यः वुञ् प्राप्तः तमुञं प्रबाध्य, अत्रापि वुञ् प्रवर्तते इति पूर्वमुक्तमेव मूले अपि गोत्रवुञोपवाद इति। समीचीनम् इति एतावान् विशेषः अस्मिन् सूत्रे वर्तते। इदानीं वयम् अग्रिमं सूत्रं प्रविशामः। अग्रिमं च सूत्रं भवति अत्र एवम्। आथर्वणिकस्येकलोपश्च इति। तत्र सूत्रे आथर्वणिकस्य इति एकं पदं भवति, षष्ठीविभक्तेः एकवचनान्तं भवति। आथर्वणिकस्य, तदनन्तरम् इकलोपश्च इति, इकलोपश्च इति द्वितीयं पदं भवति। तत्र आथर्वणिकस्य इति षष्ठ्यन्तमुक्तम्, इकलोपः, क्षन्तव्य, इकलोपश्च इति द्वितीयं पदं न, द्वितीयं पदम् इकलोपः इति, प्रथमान्तं च इति तु अव्ययम्। तत्र इकस्य लोपः इकलोपः, तस्य इकलोपस्य नैव, इकस्य लोपः इकलोपः तावदेव, यतः मूले प्रथमान्तमेव खलु इदं पदम्, इकलोपः इति। समीचीनम्। ततः प्रकृते किं किम् अनुवर्तते इति द्रष्टव्यम्। कौपिञ्जलहास्तिपदादण इत्यस्मात् सूत्रात् अण तस्येदम् इति सूत्रं प्रत्ययः परश्च ज्ञाप्रातिपदिकात् तद्धिताः समर्थानां प्रथमाद्वा शेषे इति सर्वमपि प्रकृते अनुवर्तते। एवं किल? ओह्, एतत् अस्य प्रकरणस्य अन्तिमं सूत्रम् उपस्थितम् अस्ति अस्माकं सविधे। उत्तमं, समीचीनम्। अस्य समाप्तिः यदि अद्य भवति तर्हि प्रकरणमपि परिसमाप्तं भवति। अस्तु, तर्हि कः अर्थः सूत्रस्य? मूले उक्तं, पश्यन्तु, अण् स्यादिति व्याख्याता अर्थं कथयति। आथर्वणिकशब्दात् तस्येदमित्यस्मिन् अर्थे अण् प्रत्ययो भवति इत्यर्थः। सरलः अर्थः। तत्र उच्यते अग्रे, प्रकृतेः इकस्य लोपश्चेत्यर्थः, एतावानेव अर्थः नास्ति, इतोपि सूत्रार्थः वर्तते, यतः अन्यदपि कार्यं सूत्रे उक्तं खलु। प्रकृतेः इकस्य लोपश्च इत्यर्थः, नाम प्रकृतौ यः इक इति भागः वर्तते तस्य लोपो भवति इति। एवं खलु? अग्रे उच्यते, व्याख्याता कथयति आथर्वणिकस्येति। तत्र उच्यते आथर्वणिकस्यायम् आथर्वणो धर्मः आम्नायो वा इति। मूले कथयति, नाम मूलात् व्युत्पत्तिं कथयन्नस्ति व्याख्याता। पश्यन्तु, अथर्वणा प्रोक्तः वेदः अथर्वा इत्युपचर्यते, नाम उपचारेण साध्यते। अथर्वणा प्रोक्तः, नाम अथर्वणा ऋषिणा प्रोक्तः वेदः अपि अथर्वा इत्येव भवति, उपचारात् लक्षणया उच्यते। तमधीते आथर्वणिक
एवं खलु कथयति वसन्तादित्वा ठक् वसन्तादिभ्यष्ठक् इति पूर्वं पठितं खलु अस्माभिः। अतः प्रकृते ठक् प्रत्ययः भवति। अयन् अथर्वन् शब्दः वसन्तादिगणे पठितः, अतः ठक्। एवं खलु तेन प्रोक्तम् इत्यस्मिन् अर्थे। नैव तदधीते तद्वेद इत्यस्मिन् अर्थे। तमधीते इति खलु उक्तं। तेन प्रोक्तम् इत्यत्र तु तत्र सः नाम अथर्वणा प्रोक्तः वेदः अपि अथर्वा एव इति उपचारात् साधितं, लक्षणया साधितम्। एवं खलु तर्हि आथर्वणिकशब्दः सिद्धः खलु। अग्रे कथयति आथर्वणिकस्य अयम् इत्यर्थे अनेन अणि। एवं खलु अनेन अण् भवति। केन? आथर्वणिकस्येकलोपश्च अण् भवति इको लोपे। दाण्डिनायन इति लोपाभावे नाम इक इत्यस्य लोपः भवति खलु। आथर्वणिक इत्यत्र आथर्वणिक इत्यस्मात् इक इत्येतावतः भागस्य यदि लोपः कृतः किम् अवशिष्यते? आथर्व अण् एषा स्थितिः खलु जाता। इदानीम् आथर्व अण् इत्यवस्थायाम् आथर्वण नैव आथर्वन् इति णकारः तस्य नकारस्य भवति। आथर्वण एतावान् खलु भागः। आथर्वण इत्यतः णत्वादपि पूर्वं तत्र किं भवति अन्ते अन् इति भवति। अतः अथर्वन् इति खलु शब्दः। तर्हि अथर्वन् इत्यत्र नस्तद्धिते इत्यनेन टिलोपः प्राप्यते, परन्तु दाण्डिनायन हास्तिनायन इत्यादि सूत्रं पठितं खलु अस्माभिः पूर्वं। तत्र आथर्वण इति शब्दोऽपि पठितः, अतः तेन टिलोपाभावः नाम टेः लोपाभावः निपात्यते। एवं खलु। अतः आथर्वन् आथर्वण इति रूपम् इत्यर्थः। नाम आथर्वणः इति रूपं सिद्धं भवति इति। तदेव मूले उक्तम्। आथर्वणिकस्य अयं धर्मः आम्नायः वा कः भवति? आथर्वणः भवति। आथर्वणिकस्य अयम् आथर्वणो धर्मः आम्नायो वा इति। व्याख्याता कथयति धर्मः आम्नायो वेति। कथयति चरणात् धर्माम्नायोः इत्युक्तेरिति भावः। नाम सोऽपि अत्र अर्थः ग्राह्यः चरणवाचकत्वात् इति। अग्रे ननु तस्येदमित्येव सिद्धे अण्विधिर्व्यर्थ इत्यत आह। नाम तस्येदमित्यनेन एव खलु अण् भवितुमर्हति। कुतः अण्विधानम् इत्यतः कथयति किम्? चरणाद्वुञोपवादः इति। कथयति आथर्वणिकशब्दस्य अथर्वणवेदाध्येतृवाचित्वादिति भावः। नाम गोत्रचरणाद् वुञ् इत्यस्मात् वुञ् अन्यथा भवति स्म। आथर्वणकः इत्यादि अनिष्टं रूपं भवति स्म, तन्नापेक्षितम्। तत्र इतोपि स्पष्टतां कुर्वन्नस्ति व्याख्याता। आथर्वणिकशब्दस्य अथर्वणवेदाध्येतृवाचित्वादिति भावः। नाम आथर्वणिकशब्दः अथर्वणवेदाध्येतृवाचकः वर्तते, अतः कृत्वा चरणाद्धर्माम्नायोः इति अत्र प्रवर्तते। समीचीनम्। नाम तयोः अर्थयोः भवति, परन्तु चरणाद् वुञ् इत्यनेन वुञ् अत्र प्राप्तः भवति। तं वुञं प्रबाध्य प्रकृते अणविहितः। अन्यथा सत्यं तस्येदम् इत्यनेनापि सिद्धिः भवति स्म, तथापि विशेषेण अणेव प्रकृते विहितः वर्तते इति कश्चन विशेषः एतत् सूत्रगतः भवति। एवञ्च मित्राणि, व्याख्याता कथयति इति तद्धितेषु शैषिकप्रकरणं। मूलेऽपि कथयति इति तद्धितेषु शैषिकप्रकरणं। सम्यक्। एतावता शैषिकप्रकरणम् अस्माकं सम्पन्नतां गतः। महदिदं प्रकरणम् आसीत्, महान्तः च विचारः अत्र अस्माभिः पठिताः।
अनेकः शब्दः च विनूतनः अनेकश्च अत्र अर्थः अस्माभिः ज्ञातः। अग्रिमे पाठे अग्रिमं प्रकरणम् आदाय वयं पुनरुपस्थिताः भविष्यामः। प्राग्दीव्यतीयप्रकरणम् अग्रिमम् आरप्स्यते। अद्यतनपाठस्य अत्रैव उपसंहरणं क्रियते। मुनित्रयं नमस्कृत्य उक्तीः परिभाव्य च वैयाकरणसिद्धान्तकौमुदीयं विरच्यते। एवञ्च तद्धितेषु शैषिकप्रकरणस्यास्य अयम् अन्तिमः पाठः 38 पाठः 38तमः वा पाठः सम्पन्नतां गतः। नमः सर्वेभ्यः श्रोतृभ्यः भगवद्भ्यः।